भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ शन्नो देवीरभिष्टया आपो भवन्तु पीतये संयोरभिस्रवन्तु नः। ॐ वाक् वाक् ॐ प्राणः प्राणः ॐ चक्षुः चक्षुः ॐ श्रोत्रं श्रोत्रम् ॐ नाभिः ॐ हृदयं ॐ कण्ठः ॐ शिरः ॐ बाहुभ्यां यशोबलं ॐ करतलकरपृष्ठे ॐ भुः पुनातु शिरसि ॐ भुवः पुनातु नेत्रयोः ॐ स्वः पुनातु कण्ठे ॐ महः पुनातु हृदये ॐ जनः पुनातु नाभ्याम् ॐ तपः पुनातु पादयोः ॐ सत्यं पुनातु पुनः शिरसि ॐ खं ब्रह्म पुनातु सर्वत्र ॐ भुः ॐ भुवः ॐ स्वः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् ॐ ऋतं च सत्यं चाभिद्धा तपसो अध्यजायत ततो रात्यजायत ततः समुद्रो अर्णवः ॐ समुद्रादर्णवादधे संवत्सरो अजायत अहोरात्राणि विदधद् विश्वस्यामि शतो वशी ॐ सूर्याचन्द्रमसो धाता यथा पूर्वमकल्पयत् दिवं च पृथिवीं चान्तरिक्षमथो स्वः ॐ शन्नो देवीरभिष्टया आपो भवन्तु पीतये संयोरभिस्रवन्तु नः। ॐ प्राचीदिगग्निरधिपतिरक्षितो रक्षितादित्या एषवः तेभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमायेषुभ्यो नमायेभ्यो वस्तु यो यस्मान् वेष्टि यं वयं विस्मस्तं भुजम्भे ॐ दक्षिणादिगिन्द्रोऽधिपतिश्चिरश्चिराजि रक्षिताः पितरैषवः एभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमायेषुभ्यो नमायेभ्यो वस्तु यो यस्मान् वेष्टि यं वयं विस्मस्तं भुजम्भे ॐ प्रतीचीदिग्वरुणोऽधिपतिः स्पृदाकुरक्षितान्नमिषवः एभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमायेषुभ्यो नमायेभ्यो वस्तु यो यस्मान् वेष्टि यं वयं विस्मस्तं भुजम्भे ॐ उदीचीदिक्सोमोऽधिपतिः स्वजो रक्षिता शनिरिषवः एभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमायेषुभ्यो नमायेभ्यो वस्तु यो यस्मान् वेष्टि यं वयं विस्मस्तं भुजम्भे ॐ ध्रुवादिग्विष्णुरधिपतिः कल्माषग्रीवो रक्षिता वीरुधैषवः एभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमायेषुभ्यो नमायेभ्यो वस्तु यो यस्मान् वेष्टि यं वयं विस्मस्तं भुजम्भे ॐ ऊर्ध्वादिग्बृहस्पतिरधिपतिः श्वित्रो रक्षिता वर्षमिषवः एभ्यो नमोऽधिपतिभ्यो नमो रक्षितृभ्यो नमायेषुभ्यो नमायेभ्यो वस्तु
योऽस्मान् वेष्टियं वयं द्विस्मस्तं भोजं भिदद्मः ॐ उद्वयं तमसस्परिस्वाहा पश्यन्त उत्तरं दिवं दिवत्रा सूर्यमगन्मज्योतिरुत्तमम् ॐ उदुत्यं जातवेदसं दिवं वहन्ति केतवः दृशे विश्वाय सूर्यम् ॐ चित्रं देवानामुदगादनीकं चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवी अन्तरिक्षं सूर्य आत्मा जगतस्थस्थुषश्च स्वाहा ॐ तच्चक्षुदेवहितं पुरस्तात् शुक्रमुच्चरत् पश्येम शरदा शतं जीवेम शरदा शतं शृणुयाम शरदा शतं प्रब्रवाम शरदा शतमदीनाः स्याम शरदा शतं भूयश्च शरदा शतात् ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् हे ईश्वर दयानिधे भवत्कृपयानेन जपोपासनाधिकर्मणा धर्मार्थ काम मोक्षाणां सद्य सिद्धिर्भविन्नः ॐ नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ शान्तिः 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 ॐ इति ब्रह्मयज्ञः।